श्रीगौरी ध्यानम् ओङ्कारपञ्जरशुकीमुपनिषदुद्यानकेलिकळकण्ठीम् आगमविपिनमयूरीमार्यामन्तर्विभावयेद्गौरीं नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मृताम् गौरी पद्मा शची मेधा सावित्री विजयाजय देवसेनास्वधा स्वाहा मातरो लोकमातरः धृतिः पुष्टिस्तथा तुष्टिरात्मनः कुलदेवता ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही चैव चेन्द्राणि चामुण्डा सप्तमातरः श्रीमहागौर्यै नमः हेमाद्रितनयाम् देवीम् वरदाम् शङ्करप्रियाम् लम्बोदरस्य जननीम् गौरीमावाहयाम्यहम् भवानि भवानित्वं महादेवी सर्वसौभाग्यदायिनी अनेकरत्नसंयुक्तमानसम् प्रतिगृह्यताम् श्रीपार्वतीमहाभागे शङ्करप्रियवादिनी अर्घ्यं गृहाणकल्याणी भद्रा सह पतिव्रते सौभाग्यसूत्रं वरदे सुवर्णमणिसंयुतं कण्ठे बद्धामि देवेशि सौभाग्यं देहि मे सदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते पुत्रां देहि धनं देहि सौभाग्यं देहि सुव्रते अन्यांश्च सर्वकामांश्च देहि देवी नमोस्तु ते प्रातः प्रभृतिसायन्तं सायादिप्रातरं ततः यत्करोमि जगद्योने तदस्तु तव पूजनम् श्रीमहागौर्यै नमः प्रार्थनं समर्पयामि धुरी करोतु दुरितम् दुरितं चरणपङ्कजम् नमस्ते गिरिजा गिरिजादेवी नमस्त्यैल्लोक्यनायकी नमस्ते, नमस्ते सर्वपापघ्नि स्वर्णगौरी नमोऽस्तु ते श्रीमङ्गले सकलमङ्गलजन्मभूमे श्रीमङ्गले सकलकल्मषतूलवह्ने श्रीमङ्गले सकलदानवदर्पहन्त्री श्रीमङ्गलेऽखिलमिदं परिपाहि विश्वम् सर्वं चरणारविन्दार्पणमस्तु ॐ शान्ति शान्ति शान्तिः शान्ति